अथातः सर्वरोगनिदानं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। रोगः पाप्मा ज्वरो व्याधिर्विकारो दुःखमामयः। रोगः पाप्मा ज्वरो व्याधिर्विकारो दुःखमामयः। यक्ष्मातङ्कगदाबाधा शब्दाः पर्यायवाचिनः। यक्ष्मातङ्कगदाबाधाः शब्दाः पर्यायवाचिनः। निदानं पूर्वरूपाणि रूपाण्युपशयस्तथा। निदानं पूर्वरूपाणि रूपाण्युपशयस्तथा। सम्प्राप्तिश्चेति विज्ञानं रोगाणां पञ्चधा स्मृतम्। सम्प्राप्तिश्चेति विज्ञानं रोगाणां पञ्चधा स्मृतम्। निमित्तहेत्वायतनप्रत्ययोत्थानकारणैः। निमित्तहेत्वायतनप्रत्ययोत्थानकारणैः। निदानमाहुः पर्यायैः प्राग्रूपं येन लक्ष्यते। निदानमाहुः पर्यायैः प्राग्रूपं येन लक्ष्यते। उत्पित्सुरामयो दोषविशेषेणानधिष्ठितः। उत्पित्सुरामयो दोषविशेषेणानधिष्ठितः। लिङ्गमव्यक्तमल्पत्वाद्व्याधीनां तद्यथायथम्। लिङ्गमव्यक्तमल्पत्वाद्व्याधीनां तद्यथायथम्। तदेव व्यक्ततां यातं रूपमित्यभिधीयते। तदेव व्यक्ततां यातं रूपमित्यभिधीयते। संस्थानं व्यञ्जनं लिङ्गं लक्षणं चिह्नमाकृतिः। संस्थानं व्यञ्जनं लिङ्गं लक्षणं चिह्नमाकृतिः। हेतुव्याधिविपर्यस्तविपर्यस्तार्थकारिणां। हेतुव्याधिविपर्यस्तविपर्यस्तार्थकारिणाम् औषधान्न विहाराणामुपयोगं सुखावहम्। औषधान्न विहाराणामुपयोगं सुखावहम्। विद्यादुपशयं व्याधेः स हि सात्म्यमिति स्मृतः। विद्यादुपशयं व्याधेः स हि सात्म्यमिति स्मृतः। विपरीतोऽनुपशयो व्याध्यसात्म्याभिसंज्ञितः। विपरीतोऽनुपशयो व्याध्यसात्म्याभिसंज्ञितः। यथा दुष्टेन दोषेण यथा चानुविसर्पता। यथा दुष्टेन दोषेण यथा चानुविसर्पता। निर्वृत्तिरामयस्यासौ सम्प्राप्तिर्जातिरागतिः। निर्वृत्तिरामयस्यासौ सम्प्राप्तिर्जातिरागतिः। संख्याविकल्पप्राधान्यबलकालविशेषतः। संख्याविकल्पप्राधान्यबलकालविशेषतः। साभिद्यते यथात्रैव वक्ष्यन्तेष्टौ ज्वरा इति। साभिद्यते यथात्रैव वक्ष्यन्तेष्टौ ज्वरा इति। दोषाणां समवेतानां विकल्पोंशांशकल्पना। दोषाणां समवेतानां विकल्पोंशांशकल्पना। स्वातन्त्र्यपारतन्त्र्याभ्यां व्याधेः प्राधान्यमादिशेत्। स्वातन्त्र्यपारतन्त्र्याभ्यां व्याधेः प्राधान्यमादिशेत्। हेत्वादिकार्त्स्न्यावयवैर्बलाबलविशेषणम्। हेत्वादिकार्त्स्न्यावयवैर्बलाबलविशेषणम्। नक्तं दिनर्तु भुक्तांशैर्व्याधिकालो यथामलम्। नक्तं दिनर्तु भुक्तांशैर्व्याधिकालो यथामलम्। इति प्रोक्तो निदानार्थस्तं व्यासेनोपदेक्ष्यति।
इति प्रोक्तो निदानार्थस्तं व्यासेनोपदेक्ष्यति सर्वेषामेव रोगाणां निदानं कुपितामलाः सर्वेषामेव रोगाणां निदानं कुपितामलाः तत्प्रकोपस्य तु प्रोक्तं विविधाहितसेवनम् तत्प्रकोपस्य तु प्रोक्तं विविधाहितसेवनम् अहितं त्रिविधो योगस्त्रयाणां प्रागुदाहृतः अहितं त्रिविधो योगस्त्रयाणां प्रागुदाहृतः तिक्तोषणकषायाल्परूक्षप्रमितभोजनैः तिक्तोषणकषायाल्परूक्षप्रमितभोजनैः धारणोदीरणनिशा जागरात्युच्चभाषणैः धारणोदीरणनिशा जागरात्युच्चभाषणैः क्रियातियोगभीशोकचिन्ताव्यायाममैथुनैः क्रियातियोगभीशोकचिन्ताव्यायाममैथुनैः ग्रीष्माहोरात्रिभुक्तान्ते प्रकुप्यति समीरणः ग्रीष्माहोरात्रिभुक्तान्ते प्रकुप्यति समीरणः पित्तं कट्वं लतीक्ष्णोष्णपटुक्रोधविदाहिभिः पित्तं कट्वं लतीक्ष्णोष्णपटुक्रोधविदाहिभिः शरन्मध्याह्नरात्र्यर्धविदाहसमयेषु च शरन्मध्याह्नरात्र्यर्धविदाहसमयेषु च स्वाद्वं ललवणस्निग्धगुर्वभिष्यन्दिशीतलैः स्वाद्वं ललवणस्निग्धगुर्वभिष्यन्दिशीतलैः आस्यास्वप्नसुखाजीर्णदिवा स्वप्नातिबृंहणैः आस्यास्वप्नसुखाजीर्णदिवा स्वप्नातिबृंहणैः प्रच्छर्दनाद्ययोगेन भुक्तमात्रवसन्तयोः प्रच्छर्दनाद्ययोगेन भुक्तमात्रवसन्तयोः पूर्वाह्ने पूर्वरात्रे च श्लेष्मा द्वन्द्वं तु सङ्करात् पूर्वाह्ने पूर्वरात्रे च श्लेष्मा द्वन्द्वं तु सङ्करात् मिश्रीभावात् समस्तानां सन्निपातस्तथा पुनः मिश्रीभावात् समस्तानां सन्निपातस्तथा पुनः सङ्कीर्णाजीर्णविषमविरुद्धाध्यशनादिभिः सङ्कीर्णाजीर्णविषमविरुद्धाध्यशनादिभिः व्यापन्नमद्यपानीयशुष्कशाकाममूलकैः व्यापन्नमद्यपानीयशुष्कशाकाममूलकैः पिण्याकमृद्यवसुरापूतिशुष्ककृशामिषैः पिण्याकमृद्यवसुरापूतिशुष्ककृशामिषैः दोषत्रयकरैस्तैस्तैस्तथान्न परिवर्तनात् दोषत्रयकरैस्तैस्तैस्तथान्न परिवर्तनात् ऋतोर्दुष्टात् पुरोवाताद्ग्रहावेशाद्विषाद्गरात् ऋतोर्दुष्टात् पुरोवाताद्ग्रहावेशाद्विषाद्गरात् दुष्टान्नात् पर्वताश्लेषाद्ग्रहैर्जन्मर्क्षपीडनात् दुष्टान्नात् पर्वताश्लेषाद्ग्रहैर्जन्मर्क्षपीडनात् मिथ्यायोगाच्च विविधात् पापानां च निषेवणात् मिथ्यायोगाच्च विविधात् पापानां च निषेवणात् स्त्रीणां प्रसववैषम्यात् तथा मिथ्योपचारतः स्त्रीणां प्रसववैषम्यात् तथा मिथ्योपचारतः प्रतिरोगमिति क्रुद्धा रोगाधिष्ठानगामिनीः प्रतिरोगमिति क्रुद्धा रोगाधिष्ठानगामिनीः
रसायनीः प्रपद्याशु दोषा देहे विकुर्वते रसायनीः प्रपद्याशु दोषा देहे विकुर्वते इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् तृतीये निदानस्थाने सर्वरोगनिदानं नाम प्रथमोऽध्यायः। अथातः सर्वरोगनिदानं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः। रोगः पाप्मा ज्वरो व्याधिर्विकारो दुःखमामयः यक्ष्मातङ्कगदाबाधाः शब्दाः पर्यायवाचिनः निदानं पूर्वरूपाणि रूपाण्युपशयस्तथा सम्प्राप्तिश्चेति विज्ञानं रोगाणां पञ्चधा स्मृतम् निमित्तहेत्वायतनप्रत्ययोत्थानकारणैः निदानमाहुः पर्यायैः प्राग्रूपं येन लक्ष्यते उत्पित्सुरामयो दोषविशेषेणानधिष्ठितः लिङ्गमव्यक्तमल्पत्वाद्व्याधीनां तद्यथायथम् तदेव व्यक्ततां यातं रूपमित्यभिधीयते संस्थानं व्यञ्जनं लिङ्गं लक्षणं चिह्नमाकृतिः हेतुव्याधिविपर्यस्तविपर्यस्तार्थकारिणाम् औषधान्न विहाराणामुपयोगं सुखावहम् विद्यादुपशयं व्याधेः स हि सात्म्यमिति स्मृतः विपरीतोऽनुपशयो व्याध्यसात्म्याभिसंज्ञितः यथा दुष्टेन दोषेण यथा चानुविसर्पतात् निर्वृत्तिरामयस्यासौ सम्प्राप्तिर्जातिरागतिः संख्याविकल्पप्राधान्यबलकालविशेषतः सा भिद्यते यथात्रैव वक्ष्यन्तेष्टौ ज्वरा इति दोषाणां समवेतानां विकल्पोंशांशकल्पना स्वातन्त्र्यपारतन्त्र्याभ्यां व्याधेः प्राधान्यमादिशेत् हेत्वादिकार्त्स्न्यावयवैर्बलाबलविशेषणम् नक्तं दिनर्तु भुक्तांशैर्व्याधिकालो यथामलम् इति प्रोक्तो निदानार्थस्तं व्यासेनोपदेक्ष्यति सर्वेषामेव रोगाणां निदानं कुपितामलाः तत्प्रकोपस्य तु प्रोक्तं विविधाहितसेवनम् अहितं त्रिविधो योगस्त्रयाणां प्रागुदाहृतः तिक्तोषणकषायाल्परूक्षप्रमितभोजनैः धारणोदीरणनिशाजागरात्युच्चभाषणैः क्रियातियोगभीशोकचिन्ताव्यायाममैथुनैः ग्रीष्माहोरात्रिभुक्तान्ते प्रकुप्यति समीरणः पित्तं कट्वं लतीक्ष्णोष्णपटुक्रोधविदाहिभिः शरन्मध्याह्नरात्र्यर्धविदाहसमयेषु च स्वाद्वं ललवणस्निग्धगुर्वभिष्यन्ति शीतलैः आस्यास्वप्नसुखाजीर्णदिवा स्वप्नातिबृंहणैः प्रच्छर्दनाद्ययोगेन भुक्तमात्रवसन्तयोः पूर्वाह्ने पूर्वरात्रे च श्लेष्माद्वन्द्वं तु सङ्करात् मिश्रीभावात् समस्तानां सन्निपातस्तथा पुनः सङ्कीर्णाजीर्णविषमविरुद्धाध्यशनादिभिः व्यापन्नमद्यपानीयशुष्कशाकाममूलकैः पिण्याकमृद्यवसुरापूतिशुष्ककृशामिषैः दोषत्रयकरैस्तैस्तैस्तथान्न परिवर्तनात् ऋतोर्दुष्टात् पुरोवाताद्ग्रहावेशाद्विषाद्गरात् दुष्टान्नात् पर्वताश्लेषाद्ग्रहैर्जन्मर्क्षपीडनात्
मिथ्यायोगाच्च विविधात् पापानां च निषेवणात् स्त्रीणां प्रसववैषम्यात् तथा मिथ्योपचारतः प्रतिरोगमिति क्रुद्धा रोगाधिष्ठानगामिनीः रसायनीः प्रपद्याशु दोषा देहे विकुर्वते इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् तृतीये निदानस्थाने सर्वरोगनिदानम् नाम प्रथमोऽध्यायः।